ॐ स्वामी शरणमय्यप्प अय्यप्पस्तोत्रं शबरीशं भूतनाथं सर्वलोकप्रभूजितं कलितोषहरं देवं वन्दे हरिहरात्मजम् दुःखनाशकरं मुक्तिदायिनं करुणाकरम् अभीष्टवरदं देवं वन्दे हरिहरात्मजं मणिकण्ठं महावीरं सर्वशत्रुविनाशनम् अन्नदानप्रभुं देवं वन्दे हरिहरात्मजम् कलभाभिषेकमानन्दं रूपिणं भक्तवल्सलं पुष्पाभिषेकं भक्तमनोनिर्वृदिं वन्दे हरिहरात्मजम् अष्टादशाद्रिमध्यस्थं बं विपिनस्तले विराजितं सिंहव्याघ्रं वन्दे हरिहरात्मजम् तत्त्वमसि वाख्यार्थबोधिनं परमात्मनं देवदेवस्वामी वन्दे हरिहरात्मजम् शरणमन्द्रघोषम् प्रपन्नरक्षकं देवं शबरीश्वरं वन्दे हरिहरात्मजम् भस्माभिषिक्तं चिन्मुद्रं जडाधारिणमव्ययं ध्यानस्तं दृढवृतं वन्दे हरिहरात्मजम् बरक्षगं रोगमुक्तिदं श्रीशनीश्वरं धर्मशास्तारमय्यप्पस्वामी वन्दे हरिहरात्मजं शरणं स्वामि शरणमय्यप्प शरणं सदा जपमन्त्रं दुःख नाशगं मोक्षदायगं वन्दे हरिहरात्मजम् ॐ स्वामी शरणमय्यप्पा